अन्धे अन्तिनि नमः रुन्थे रुन्धिनि नमः झम्बे झम्बिनि नमः मोहे मोहिनि नमः स्तम्भस्तम्बिनि नमः सर्वदुष्टप्रदुष्टानाम् सर्वेषाम् सर्ववाक्षिद्धसच्चुर्मुखगतिजित्वा स्तम्भनम् कुरु कुरु शीघ्रम् वश्यम् ऐम् टहडहडहडहुम् अस्त्रायपठ ॐ ऐं श्रीं श्रीं ऐं लौं ऐं नमो भगवति वार्तालि वार्तालि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्धिनि नमः रुन्थे रुन्धिनि नमः झम्बे झम्बिनि नमः मोहे मोहिनि नमः स्तम्भ स्तम्भिनि नमः सर्वदुष्टप्रदुष्टाणाम् క్షిద్ధసర్ముఖగతిజివా స్తంబనం కురు కురు శీఘ్రం వశ్యం ఐంగ్ ్లౌహడహు అస్త్రాయపట్్రీం శ్రీ ఐం నమో భగవతి వార్తా వార్తా వారాహి వారాహి वराहमुखि वराहमुखि अन्धे नमः रुन्थे रुन्धिनि नमः झम्ब झम्बिनि नमः मोह मोहि नमः स्तम्भ स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानाम् सर्वेषाम् सर्ववाक्षिद्धसच्चुर्मुखगतिजित्वा स्तम्बनम् कुरु कुरु शीघ्रम् वश्यम् ऐम् ध्यौ टहडहडहडहु अस्ताय पठं ्रीं श्रीं ऐं लौं ऐं नमो भगवति वार्तालि वार्तालि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्धिनि नमः रुन्थे रुन्धिनि नमः झम्बे झम्बिनि नमः मोह मोहिनि नमः स्तम्भस्तम्भिनि नमः सर्वदुष्टप्रदुष्टाणाम् सर्वेषाम् सर्ववाक्षिद्धसक्षुर्मुखगतिजित्वा स्तम्भनम् कुरु कुरु शीघ्रम् वश्यम् ऐम् लौ टहडहडहडहुम् अस्त्रायपठीं श्रीम् ऐम् लौ ऐम् नमो भगवति वार्तालि वार्तालि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्धिनि नमः रुन्धे रुन्धिनि नमः झम्भ झम्बिनि नमः मोह मोहिनि नमः स्तम्भ नमः सर्वदुष्टप्रदुष्टाणाम् सर्वेषाम् सर्ववाक्षिद्धसक्षुर्मुखगतिजित्वा स्तम्भनम् कुरु कुरु शीघ्रम् वश्यम् ऐम् ह्लौ डहडहडहडहुम् अस्त्रायपठीं श्रीं ऐं लौ ऐं नमो भगवति वार्तालि वार्तालि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्धिनि नमः रुन्धे रुन्धिनि नमः झम्भे झम्बिनि नमः मोह मोहि नमः स्तम्भ स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानाम् सर्वेषाम् सर्ववाक्षिद्धसच्चुर्मुखगतिजिक्त्वा स्तम्भनम् कुरु कुरु शीघ्रम् वश्यम् ऐम् ध्यौ अस्त्रायपठ ॐ ऐं श्रीं ऐं लौं ऐं नमो भगवति वार्तालि वार्तालि वाराहि वाराहि वराहमुखि वराहमुखि अन्ते अन्धिनि नमः रुन्थे रुन्धिनि नमः झम्ब झम्बिनि नमः मोह मोहिनि नमः स्तम्भस्तम्भिनि नमः सर्वदुष्टप्रदुष्टाणाम् सर्वेषाम् सर्ववाक्षिद्धसच्चुर्मुखगतिजित्वा स्तम्बनम् कुरु कुरु शीघ्रम् वश्यम् ऐम् ह्लौ टहडहडहडहुम् ऐं लौ ऐं नमो भगवति वार्तालि वार्तालि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्धि नमः रुन्थे रुन्धि नमः झम्ब झम्बि नमः मोह मोहि नमः स्तम्भ स्तम्बिनि नमः सर्वदुष्टप्रदुष्टानाम् सर्वेषाम् सर्ववाक्षिद्धसक्षुर्मुखगतिजित्वा स्तम्भनम् कुरु कुरु शीघ्रम् वश्यम् ऐम् ह्यौ अस्त्रायपठ टहडहडहडहुम् अस्त्रायपठीं श्रीं ऐं लौ ऐं नमो भगवति वार्तालि वार्तालि वाराहि वाराहि वराहमुखि वराहमुखि अन्ते अन्धिनि नमः रुन्धरुन्धिनि नमः झम्बझ झम्बिनि नमः मोह मोहिनि नमः स्तम्भस्तम्भिनि नमः सर्वदुष्टप्रदुष्टानाम् सर्वेषाम् सर्ववाक्षिद्धसक्षुर्मुखगतिजिक्त्वा स्तम्भनम् कुरु कुरु शीघ्रम् वश्यम् ऐम् ह्यौ टहडहडहडहुम् अस्त्रायपठ ैं ह्रीं श्रीं ऐं लौं ऐं नमो भगवति वार्तालि वार्तालि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्धिनि नमः रुन्धे रुन्धिनि नमः झम्भ झम्बिनि नमः मोह मोहिनि नमः स्तम्भस्तम्भिनि नमः सर्वदुष्टप्रदुष्टाणाम् सर्वेषाम् सर्ववाक्षिद्धसच्चुर्मुखगतिजिह्वा स्तम्बनम् कुरु कुरु शीघ्रम् वश्यम् ऐम् ह्यौ श्रीं ऐं लौ ऐं नमो भगवति वाक्तालि वाक्तालि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्धि नमः रुन्थे रुन्धि नमः झम्भ झम्बि नमः मोहे मोहि नमः स्तम्भ स्तम्भि नमः सर्वदुष्टप्रदुष्टानाम् सर्वेषाम् सर्ववाक्षिद्धसच्चुर्मुखगतिजित्वा स्तम्भनम् कुरु कुरु शीघ्रम् वश्यम् ऐम् ह्यौ टहडहडहडहुम् अस्त्रायपठन्द्रीं श्रीं ऐं ऐं नमो भगवति वार्तालि वार्तालि वाराहि वाराहि वराहमुखि वराहमुखि अन्ते अन्ति नमः रुन्थे रुन्धि नमः झम्ब झम्बि नमः मोहे मोहि नमः स्तम्भ स्तम्बिनि नमः सर्वदुष्टप्रदुष्टाणाम् सर्वेषाम् सर्वपाक्षिद्धसक्षुर्मुखगतिजित्वा स्तम्बनम् कुरु कुरु शीघ्रम् वश्यम् ऐम् ध्यौ टहडहडहडहुम् अस्त्रायपठ ॐ ऐं श्रीं श्रीं ऐं लौ ऐं नमो भगवति वार्तालिवार्तालि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्धिनि नमः रुन्थे रुन्धिनि नमः झम्भ झम्बिनि नमः मोह मोहिनि नमः स्तम्भस्तम्भि नमः सर्वदुष्टप्रदुष्टाणाम् सर्वेषाम् सर्ववाक्षिब्दसक्षुर्मुखगतिजिह्वा स्तम्बनम् कुरु कुरु शीघ्रम् वश्यम् ऐम् द्यौ डहडहडहडहुम् अस्त्रायपथ्रीं श्रीम् ऐं नमो भगवति वार्तालि वार्तालि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्धि नमः रुन्थे रुन्धि नमः झम्ब झम्बि नमः मोहे मोहि नमः स्तम्भ स्तम्भिनि नमः सर्वदुष्टप्रदुष्टाणाम् सर्वेषाम् सर्ववाक्षिद्धसक्षुर्मुखगतिजिक्वा स्तम्भनम् कुरु कुरु शीघ्रम् वश्यम् ऐम् ह्यौ ढहडहडहडहुम् अस्त्रायपठन्द्रीं श्रीं ऐं लौ ऐं नमो भगवति वार्तालि वार्तालि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्धिनि नमः रुन्थ रुन्धिनि नमः झम्बझ झम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्बिनि नमः सर्वदुष्टप्रदुष्टानाम् सर्वेषाम् सर्ववाक्षिद्धसच्चुर्मुखगतिजिक्त्वा स्तम्बनम् कुरु कुरु शीघ्रम् वश्यम् ऐम् ह्यौ टहडहडहडहुम् अस्त्रायपठ ॐ ऐं ग्रीं श्रीं ऐं लौं ऐं नमो भगवति वार्तालिवार्तालि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्धिनि नमः रुन्थे रुन्धिनि नमः झम्ब झम्बिनि नमः मोहे मोहिनि नमः स्तम्भस्तम्भिनि नमः सर्वदुष्टप्रदुष्टानाम् सर्वेषाम् सर्ववाक्षिद्धसच्छुर्मुखगतिजित्वा स्तम्बनम् कुरु कुरु शीघ्रम् वश्यम् ऐङ्ग्लौ टहडहडहडहुम् अस्त्रायपठीं श्रीम् ऐङ्ग्लौ ऐं नमो भगवति वार्तालि वार्तालि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्धि नमः रुन्धे रुन्धिनि नमः झम्भ झम्बिनि नमः मोह मोहिनि नमः स्तम्भ स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानाम् सर्वेषाम् सर्ववाप्सिद्धसक्षुर्मुखगतिजिक्त्वा स्तम्भनम् कुरु कुरु शीघ्रम् वश्यम् ऐम् ग्रीं श्रीं ऐं श्री ऐं नमो भगवति वार्तालि वार्तालि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्धिनि नमः रुन्थ रुन्धिनि नमः झम्बझ झम्बिनि नमः मोह मोहि नमः स्तम्भ स्तम्भिनि नमः सर्वदुष्टप्रदुष्टाणाम् सर्वेषाम् सर्ववाक्षिद्धसच्छुर्मुखगतिजिक्त्वा स्तम्भनम् कुरु कुरु शीघ्रम् वश्यम् ऐम् ध्यौ टहडहडहडहुम् अस्त्रायपठ ॐ ऐं क्रीं श्रीं ऐं लौ ऐं नमो भगवति वार्तालि वार्तालि वाराहि वाराहि वराहमुखि वराहमुखि अन्ते अन्धिनि नमः रुन्थे रुन्धिनि नमः झम्ब झम्बिनि नमः मोह मोहिनि नमः स्तम्भस्तम्भिनि नमः सर्वदुष्टप्रदुष्टानाम् सर्वेषाम् सर्ववाक्षिद्धसच्चुर्मुखगतिजित्वा स्तम्बनम् कुरु कुरु शीघ्रम् वश्यम् ऐम् ह्यौ टहडहडहडहुम् ऐं श्रीम् ऐं नमो भगवति वार्तालि वार्तालि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्धि नमः रुन्थे रुन्धि नमः झम्बे झम्बि नमः मोहे मोहिनि नमः स्तम्भ स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानाम् सर्वेषाम् सर्ववाक्षिद्धसक्षुर्मुखगतिजिक्त्वा स्तम्भनम् कुरु कुरु

w はい。<music>

காத்திடுவாய் உலகம் போட்டும் தாயே நீ அம்மா ஆயிரம் கண்கள் உடையவள் அம்மா பஞ்ச பஞ்சி தா பீடத்தில் அமர்ந்தவளே வேண்டிய வரத்தினை எமக்கு தந்தருவாய் சங்கு சக்கரம் உடையவளே ஏகுல கை ஏந்தியவளே ஏழையின் புறையினை போக்கிடுவாய் தினமும் என்னை காத்திடுவாய் ஓம் மந்திர தந்திரம் உடையவளே ஓங்காரம் தந்த வேத பொருளே ஓடியே வந்து எம்மை காத்திடுவாய் ஓடியே வந்து എമ്മ കാത്തിടുവാ நெஞ்சம் இன்பமம்மா வீழ்ந்த ஏமக்கு விளக்கானாயே தாழ்ந்த ஏமக்கு தாயானாயே பயணம் மறந்து நின்றே நம்மா காட்டி நின்றாயம்